द्वादशस्कन्धः अतः प्रथमोऽध्यायः फस्ट् चाप्टर् रागं भूपालं राज उवाच स्वदामानुगते कृष्णे यदुवंशविभूषणे कस्य वंशः भवत्पृथ्व्यामेतदा चक्ष्व मे मुने श्रीशुक उवाच योऽन्त्यः पुरञ्जयो नाम भाव्यो वार्हतृतो नृप तस्य अमात्यः तु शुनकः त्वा स्वामिनमात्मजम् प्रत्योदसंख्यं राजानं कर्ता यत्पालकस्तुतः विशाखयूपः तत्पुत्रः भविता राजकस्ततः नन्दिवर्धनः तत्पुत्रः पञ्चप्रत्योदगाः तनायिमे अष्टत्रिंशोत्तरशतं मोक्ष्यन्ति पृथिवीं नृपाः शिशुनागस्ततो भव्यः काकवर्णस्तु तत्सुतः क्षेमधर्मादस्य सुतः क्षेत्रज्ञः क्षेमधर्मजः विधिसारस्सुतस्तस्य जातशत्रुः भविष्यति दर्भगस्तत्सुतो भावी दर्भगस्याजयस्तुतः नन्दिवर्धन आजेयो महानन्दिः सुतस्ततः शिशुनागादशैवैते शत्युत्तरशतत्रयम् समाभोक्ष्यन्ति पृथिवीं कुरुश्रेष्ठकलौ नृपाः महानन्दिसुतो राजन् शूद्री गर्भोद्भवो बली महापद्मपतिः कश्चित् नन्दक्षत्रविनाशकृत् ततो नृपा भविष्यन्ति शूद्रप्राया स्वधार्मिकाः स एकच्छत्रां पृथिवीमनुलङ्घितशासनः शासिष्यति महापद्मः द्वितीय इव भार्गवः तस्य चाष्टौ भविष्यन्ति सुमाल्यः प्रमुखा सुताः य इमा भोक्ष्यन्ति महीं राजानस्पशतं समाः नवनन्दानुजः कश्चित् प्रपन्नानुद्धरिष्यति तेषामभावे जगति मौर्या भोक्ष्यन्ति वै खलु स एव चन्द्रगुप्तं वै द्विजो राज्येऽभिषिक्ष्यति तत्सुतो वारिसारस्तु ततश्चाशोकवर्धनः सुयशा भविता तस्य सङ्गतः सुयशस्तुतः शालिशूकस्ततस्तस्य सोमशर्मा भविष्यति शतधन्वा ततस्तस्य भविता तद्बृहत्कृतः मौर्या ह्येते दश नृपाः सप्तत्रिंशच्चतुत्तरम् समाभोक्ष्यन्ति पृथिवीं खलु कुरुकुलोद्वः हत्वा बृहद्रथं मौर्यं तस्य सेनापतिः खलु पुष्पमित्रस्तु शृङ्गाह्वः स्वयं राज्यं करिष्यति अग्निमित्रः ततस्तस्मात् सुज्येष्ठोत भविष्यति वसुमित्रो भद्रकश्च पुलिन्दो भविता ततः ततो घोषस्तुतस्तस्मात् रुद्रमित्रो भविष्यति ततो भागवतस्तस्मात् देवभूतिरिनिःसृतः शृङ्गादशैते भोक्ष्यन्ति भूमिं वर्षशताधिकम् ततः कन्दानीयं भूमिः यास्यति अल्पगुणान् नृप शृङ्गं हत्वा देवभूतिं कण्डो मात्यस्तु काबिनं स्वयं करिष्यते राज्यं वसुदेवो महामतिः तस्य पुत्रस्तु भूमित्रः तस्य नारायणस्तुतः नारायणस्य भविता सुशर्मा नाम विश्रुतः कान्यायनाय मे भूमिं चत्वारिंशच्च पञ्च च शतानि त्रीणि मोक्ष्यन्ते वर्षाणां च कलौ युगे हत्वा कान्वं सुशर्मानं तद्भृत्यो वृषलो बली गा मोक्ष्यन्ति अन्द्रजातीयः कञ्चित् कालमसत्तमः कृष्णनामा तद्भ्राता भविता पृथिवीपतिः श्रीशान्तकर्णः तत्पुत्रः पौर्णमासस्तु तत्सुतः लम्बोदरस्तु तत्पुत्रः तस्मात् चिबिलिको नृपः मेघस्मादिश्चिबिलकात् हठमानस्तु तस्य च अनिष्टकर्णालेयः दलगस्तस्य चात्मजः पुरीशभीरुः तत्पुत्रः ततो राजा सुनन्दनः चकोरो भगवो यत्र शिवस्वातिररिन्दमः तस्यापि गोमती पुत्रः पुरीमान् भविता ततः मेधशिरा शिवस्कन्दः यज्ञश्रीः तत्सुतस्ततः विजयः तत्सुतो भव्यः चन्द्रविख्यः सनोमतिः एते नृपतयः चत्वार्यब्धशतानि च षट्पञ्चाशत् पृथिवीं मोक्ष्यन्ति कुरु नन्दन सप्तावीरावभृत्या दशगर्दभिदो नृपाः शङ्काः षोडश भूपाला भविष्यन्ति यतिरो नृपाः चतुष्टु यवना भाव्याः चतुर्दश तुरुष्ककाः भूयोदश वरुण्डाश्च मौना एकादशैव तु एते भोक्ष्यन्ति पृथिवीं दशवर्षशतानि च नवाधिकाञ्च नवतिं मौना एकादश क्षितिं भोक्ष्यन्ति अप्तशतान्यङ्ग त्रीणि तैः संस्थिते ततः किलिकिलायां नृपतयः भूतनन्दो तवङ्गिरिः
शिशुनन्दिश्च तद्भ्राता यशोनन्दिः प्रवीरकः इत्येते वै वर्षशतं भविष्यन्ति अधिकानि षट् तेषां त्रयोदश सुता भवितारश्च बाल्हिकाः पुष्पमित्रोत्तराजन्यः दुर्मित्रोऽस्य तथैव च एककाला इमे भूपाः सप्तान्त्राः सप्तकोसलाः विदूरपतयो भाव्याः निषदाः तथैव हि मागधानां तु भविता विश्वस्फूर्तिः पुरञ्जयः करिष्यत्यपरो वर्णान् पुलिन्दयद् द्रुमद्रकान् प्रजाश्च ब्रह्मभूयिष्ठाः स्थापयिष्यति दुर्मतिः वीर्यवान् क्षत्रमुत्साद्य पद्मवत्यां स वै पुरी अनुगङ्गामप्रयागं मुक्तां मोक्ष्यति मेदिनी सौराष्ट्रवन्द्याभिराश्च शूरा अद्भुतमालवाः राज्ञा द्विजा भविष्यन्ति क्षुद्रप्राया जनाधिपाः सिन्धोः तगं चन्द्रभागां कौन्तीं काश्मीरमण्डलम् भोक्ष्यन्ति शूद्राव्रात्याद्याः म्लेच्छाः च ब्रह्मवर्चसः तुल्यकाला इमे राजन् म्लेच्छप्रायाश्च भूभृतः एते अधर्माणतपराः फल्गुदातीतीव्रमन्यवः द्विजघ्नाश्च परदारधनादिताः उदिताः तमितः प्रायाः अल्पसत्त्वाल्पकायुषः असंस्कृताः क्रियाहीना रजसा तमसा वृताः प्रजास्ते भक्षयिष्यन्ति म्लेच्छा राजन्यरूपिणः तन्नाथास्ते जनपदाः तच्चीलाचारवादिनः अन्योन्यतो राजविश्च क्षयं यास्यन्ति पीडिताः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे प्रथमोऽध्यायः। श्री हरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।